प्राप्य पाण्डुराभ्रघनप्रभम् तिस्रः कक्षारथेनैव विवेशमुनिसत्तमः तमागतं ऋषिं रामस्त्वरन्निव ससम्भ्रमः मानयिष्यन् समानार्हं निश्चक्राम निवेशनात् अभ्येत्य त्वरमाणश्च रथाभ्यासं मनीषिणः ततोऽवतारयामास परिगृह्य रथात् स्वयं स चैनं प्रश्रितं दृष्ट्वा सम्भाष्याभिप्रसाद्य च प्रियार्हं हर्षयन् राममित्युवाच पुरोहितः प्रसन्नस्ते पिता राम यौवराज्यमवाप्स्यसि उपवासं भवानद्य करोतु सह सीतया प्रातस्त्वामभिषेक्ता हि यौवराजेन राधिपः पिता दशरथः प्रीत्या ययाति नहुषो यथा इत्युक्त्वा स तदा राममुपवासं यतव्रतम् मन्त्रवत् कारयामास वैदेह्या सहितं मुनिः ततो यथावत् रामेण स राज्ञो गुरुरर्चितः अभ्यनुज्ञाप्य काकुत्स्थं ययौ रामनिवेशनात् सुहृद्भिस्तत्र रामोऽपि सहासीनः प्रियं वदै सभाजितो विवेशाथ ताननुज्ञाप्य सर्वशः हृष्टनारीनरयुतं रामवेश्मत्तदा बभौ यथावत्तद्विजगणं प्रफुल्लनलिनं सरः स राजभवनं प्रख्यातस्मात् रामनिवेशानात् निर्गत्य ददृशे मार्गं वसिष्ठो जनसंवृतम् बृन्दबृन्दैरयोध्यायां राजमार्गाः समन्ततः बभूवुरभिसंवादा कुतूहलजनैर्वृता जनबृन्दोर्मिसङ्घर्ष हर्षस्वनवतस्तदा बभूव राजमार्गस्य सागरस्येव निस्वनः सिक्तसंमृष्टरथ्या हि तदहर्वनमालिनी आसीदयोध्यानगरी समुच्छ्रितगृहध्वजा तदा ह्ययोध्यानिलयः सस्त्रीबालाबलोजनः रामाभिषेकमाकाङ्क्षन्नाकाङ्क्षदुदयं रवे प्रजालङ्कारभूतं च जनस्यानन्दवर्धनम् उत्सुको भूजनो द्रष्टुं तमयोध्यामहोत्सवम् एवं तज्जनसंवादं राजमार्गं पुरोहितः व्यूहन्निव जनौघं तं शनैराजकुलं ययौ सिताभ्रशिखरप्रभ्यं प्रासादमधिरोह्य सः समियाय नरेन्द्रेण शक्रेणेव बृहस्पतिः तमागतमभिपेक्ष्य हित्वा राजासनं नृपः पप्रच्छ स च तस्मै तत्कृतमित्यभ्यवेदयत् चैव तदा तुल्यं सहासिना सभासदः आसनेभ्यः समुत्तस्थो पूजयन्तः पुरोहितम्
गुरुनाथोऽभ्यनुज्ञातो मनुजौघं विसृज्य तं विवेशान्तपुरं राजा सिंहो गिरिगुहामिव तदग्रवेश प्रमदाजनाकुलं महेन्द्रवेश्मप्रतिमं निवेशनं विदीपयंश्चारु विवेश पार्थिव शशिव तारागणसङ्कुलं नभः। गते पुरोहिते रामः स्नातो नियतमानसः सह पत्न्या विशालाक्षा नारायणमुपागमत् प्रगृह्य शिरसा पात्रीं हविषो विधिवत्तदा महते दैवतायाज्यं जुहाव ज्वलिते नले शेषं च हविषस्तस्य प्राशाशास्यात्मनः प्रियं ध्यायन्नारायणं देवं स्वास्तीर्णे कुशसंस्तरे। वाक्यतः सह वैदेह्या भूत्वा नियतमानसः श्रीमत्यायतने विष्णो शिष्ये नरवरात्मजः एक्यामावशिष्टायां रात्र्यां प्रतिविबुध्य सः अलङ्कारविधिं कृत्स्नं कारयामास वेश्मनः तत्र शृण्वन् सुखावाच सूतमागधवन्दिना सध्यामुपासीनो जजापयतमानसः तुष्टावप्रणतश्चैव शिरसा मधुसूदनं विमलक्षोमसंवीतो वाचयामास सद्विजान् तेषां पुण्याः घोषोऽथ गम्भीरमधुरस्तदा अयोध्यां पूरयामास तूर्यघोषानुनादितः कृतोपवासं तु तदा वैदेह्या सह राघवम् अयोध्यानिलयः श्रुत्वा सर्वः प्रमुदितो जनः ततः पौरजनः सर्वः श्रुत्वा रामाभिषेचनम् प्रभातां रजनी दृष्ट्वा चक्रे शोभयितुं पुरीं सिताभ्रशिखराभेषु देवतायतनेषु च चतुष्पथेषु रथ्यासु चैतेष्वट्टालकेषु च नानापण्यसमृद्धेषु वणिजामापणेषु च कुटुम्बिनां समृद्धेषु श्रीमत्सु भवनेषु च सभासु चैव सर्वासु वृक्षेष्वालक्षितेषु च ध्वजाः समुच्छ्रिताश्चित्राः पताकाश्चाभवंस्तथा नटनर्तकसङ्घानां गायकानां च गायताम् मनःकर्णसुखावाच शुश्रुवुश्च ततस्ततः रामाभिषेकयुक्ताश्च कथाश्च क्रुरुमिथो जना रामाभिषेके सम्प्राप्ते चत्वरेषु गृहेषु च बालापि क्रीडमाना गृहद्वारेषु सङ्घर्षः रामाभिषवसंयुक्ताश्चक्रुरेवं मिथः कथा।
तथा कृतपुष्पोपहारश्च धूपगन्धाधिवासितः राजमार्गः कृतः श्रीमान् पौरे रामाभिषेचने प्रकाशकरणार्थं च निशागमनशङ्कया दीपवृक्षांस्तथा चक्रुरनुरध्यासु सर्वशः अलङ्कारं पुरस्यैवं कृत्वा तत्पुरवासिनः आकाङ्क्षमाणा रामस्य यौवराज्याभिषेचनम् समेत्य सङ्घर्षः सर्वे चत्वरेषु सभासु च कथयन्तो मिथस्तत्र प्रशशंसुर्जनाधिपम् अहो महात्मा राजायमिक्ष्वाकुकुलनन्दनः ज्ञात्वा यावृद्धमात्मानं रामं राज्येऽभिषेक्ष्यति सर्वेऽप्यनुगृहीता स्मोयन्नो रामो महीपति चिराय भविता कोप्ता दृष्टलोकपरावरः अनुत्थतमना विद्वान् धर्मात्मा भ्रातृवत्सलः यथा च भ्रातृषु स्निग्धस्तथा स्मास्वपि राघव चिरं जीवतु धर्मात्मा राजा दशरथो नघः यत्प्रसादोऽनभिषिक्तं तु रामं द्रक्ष्यामहे वयम् एवं विधं कथयतां पौराणां शुश्रुवुस्कदा दिग्भ्योऽपि श्रुतवृत्तान्ता प्राप्ता जानपदा जना ते तु दिग्भ्यः पुरीं प्राप्ता द्रष्टुं रामाभिषेचनं रामस्य पूरयामासो पुरीं जानपदा जना जनौघैस्तैर्विसर्पद्धे शुश्रुवे पत्रनिस्वनः पर्वसूदीर्णवेगस्य सागरस्येव निस्वनः ततस्तदिन्द्रक्षयसन्निभं पुरं तित्रक्षुभिर्जान् नपदैरुपगतैः समन्ततसस्वनमाकुलम् अभौ समुद्रयादुभिरिवार्णवोदकम् ज्ञातिदासी यतो जाता कैकेय्यास्तु सहोषिता प्रासादं चन्द्रसङ्काशमारुरोह यदृच्छया सिक्तराजपथां कृत्स्नां प्रकीर्णकुसुमोत्कराम् अयोध्यामन्थरा तस्मात् प्रासादादन्ववेक्षत पताकाभिर्वरार्हाभिर्ध्वजैश्च समलङ्कृताम् भृतां छन्दपथैश्चापि शिरस्नातजनैर्वृताम् माल्यमोदकहस्तैश्च विजेन्द्रैरभिनादिताम् शुक्लदेवगृहद्वारां सर्ववादित्रनिस्वना सम्प्रहृष्टजनाकीर्णां ब्रह्मघोषाभिनादितां प्रहृष्टवरहस्त्यश्वां सम्प्रनर्दितगोवृषाम् प्रहृष्टमुदितैः पौरैरुच्छ्रितध्वजमालिनी अयोध्यां मन्थरा दृष्ट्वा
स्थितां दृष्ट्वा धात्रीं पप्रच्छ मन्थरा उत्तमेनाभिसंयुक्ता हर्षेणार्थपरा सती राममाता धनं किन्नु जनेभ्यः सम्प्रयच्छति अतिमात्रप्रहर्षोऽयं किं जनस्य च शंसमे कारयिष्यति किं वापि सम्प्रहृष्टो महीपतिः विदीर्यमाना हर्षेण धात्री तु परयामुदा आचचक्षेथ कुब्जायै भूयसी राघवश्रियम् श्वः पुष्येन जितक्रोधं यौवराज्येन राघवम् राजा दशरथो राममभिषेचयितानघम् धात्र्यास्तु वचनं श्रुत्वा कुब्जा क्षिप्रममर्षिता कैलासशिखराकारा प्रासादादवरोहत सा दह्यमाना कोपेन मन्थरा पापदर्शिनी शयानामेत्य कैकेयीनिदं वचनं ब्रवीत् उत्तिष्ठ मूढे किं शेषे भयं त्वामभिवर्तते उपप्लुता मोघेन किमात्मानं न बुध्यसे अनिष्टे सुभगाकारे सौभाग्येन विकथसे जलं हि तव सौभाग्यं नद्यास्रोत इवोष्णगे एवं उक्ता तु कैकेयीरुष्टया परुषं वचः कुब्जया पापदर्शिन्या विषादमगमत्परम् कैकेयी त्वब्रवीत् कुब्जां कच्चित् क्षेमं नु मन्थरे विषण्णवदनां हि त्वां लक्षये भृशदुःखिताम् मन्थरा तु वच श्रुत्वा कैकेय्या मधुराक्षरम् उवाच क्रोधसंरुक्ता वाक्यं वाक्यविशारदा सा विषण्णतरा भूत्वा कुब्जा तस्या हितैषिणी दिशादयन्ति प्रोवाच भेदयन्ति च राघवम् अक्षय्यं सुमहद्देवि प्रवृत्तं त्वद्विनाशनं रामं दशरथो राजा यौवराज्येऽभिषेक्ष्यति सास्म्यगाधे भये मथ्ना दुःखशोकसमन्विता दह्यमानानलेनेव त्वद्धितार्थमिहागता तव दुःखेन कैकेयी मम दुःखं महत् भवेत् त्वद्वृद्धो मम वृद्धिश्च भवेदत्र न संशयः नराधिपकुले जाता महिषी त्वं महीपते उग्रत्वं राजधर्माणां कथं देवि न बुध्यसे धर्मावादी शठो भरता श्लक्ष्णवादी च दारुणः
शुद्ध भावेन जानीषे तेनैव मति सन्धिता उपस्थितः प्रयुञ्जानस्त्वयि सान्त्वमनर्थकम् अर्थेनैवाद्यते भर्ता कौसल्यां योजयिष्यति उपवाह्य सदुष्टात्मा भरतं तव बन्धुषु काले स्थापयिता रामं राज्ये निहतकण्टके शत्रुः पतिप्रवादेन मात्रेव हितकाम्यया आशीविषैवाङ्केन बाले परिधृतस्त्वया यथा हि कुर्यात् सर्पो वा शत्रुर्वा प्रत्युपेक्षितः राज्ञा दशरथेनाद्य सपुत्रा त्वं तथा कृता सान्त्वेन बाले नित्यसुखोचिते रामं स्थापयता राज्ये सानुबन्धा हतायसि सा प्राप्तकालं कैकेयी क्षिप्रं कुरु हितं तव त्रायस्व पुत्रमात्मानं मां च विस्मयदर्शने मन्थाराया वचः श्रुत्वा शयाना सा शुभानना उत्तस्थौ हर्षसम्पूर्णा चन्द्रलेखेव शारदी अतीव सा तु संहृष्टा कैकेयी विस्मयान्विता एकमाभरणं तस्यै कुब्जायै प्रददौ शुभम् दत्त्वा त्वाभरणं तस्यै कुब्जायै मदोत्तमा कैकेयी मन्थरां दृष्ट्वा पुनरेवाब्रवीदिदम् इदं तु मन्थरे मह्यमाख्यासि परमं प्रियम् एतन्मे प्रियमाख्यातुः किं वा भूयः करोमि ते रामे वा भरते वाहं विशेषं नोपलक्ष्ये तस्मात् तुष्टास्मि यद्राजा रामं राज्येऽभिषेक्ष्यति न मे परं किञ्चिदितस्त्वया पुनः प्रियं प्रियार्हे सुवचं वचः परम् तथा यवोचस्त्वमतः प्रियोत्तरं वरं परं ते प्रददामि तं वृणु मन्थरा त्वभ्यसूयैनामुत्सृजाभरणं च तत् उवाचेदं ततो वाक्यं कोपदुःखसमन्विता हर्षं किमिदमस्थाने कृतवत्यसि बाल
विषे शोकसागरमध्यस्थमात्मानं नावबुध्यसे मनसा प्रहसामि त्वां देवि दुःखार्दिता सती यच्छोचितव्यहृष्टासि प्राप्येदं व्यसनं महत् शोचामि दुर्मतित्वं ते काहि प्राज्ञा प्रहर्षयेत् अरे सपत्नी पुत्रस्य वृद्धिं मृत्योरिवागताम् भरतादेव रामस्य राज्यसाधारणात् भयम् तद्विचिन्त्य विषण्णास्मि भयं भीताधिजायते लक्ष्मणो हि महेश्वासो रामं सर्वात्मना गतः शत्रुघ्नश्चापि भरतं काकुत्स्थं लक्ष्मणो यथा प्रत्यासन्नक्रमेणापि भरतस्यैव भामिनी राजक्रमो विप्रकृष्टस्तयोस्तावत्कनीयसोह विदुषः क्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेपे रामस्य चिन्तयन्ति तवात्मजम् सुभगा खलु कौशल्या यस्या पुत्रोऽभिषेक्ष्यते यौवराज्येन महताश्वः पुष्येण द्विजोत्तमैः प्राप्तां सुमहतीं प्रीतिं प्रतीतां हतद्विषम् उपस्थास्यसि कौसल्यां दासीवत्तत्वं कृताञ्जलिः एवं चित्त्वं सहास्माभिस्तस्य प्रेष्या भविष्यसि पुत्रश्च तव रामस्य प्रेष्यभावं गमिष्यति हृष्टा खलु भविष्यन्ति रामस्य परमास्त्रियः अप्रहृष्टा भविष्यन्ति स्नुषास्ते भरतक्षये तां दृष्ट्वा परमप्रीतां ब्रुवन्ति मन्थरां ततः रामस्यैव गुणान् देवी कैकेयी प्रशशंसः धर्मज्ञो गुरुभिर्दान्त कृतज्ञः सत्यवाक्शुचिः रामो राज्ञ सुतो ज्येष्ठो यौवराज्यमतोऽर्हति भ्रातॄन् भृत्याश्च दीर्घायुः पितृवत् पालयिष्यति सन्तपस्यसे कथं कुब्जे श्रुत्वा रामाभिषेचनम् भरतश्चापि रामस्य ध्रुवं वर्षशतात् परम् पितृपैतामहं राज्यमवाप्ता पुरुषर्षभः सात्वमभ्युदये प्राप्ते वर्तमाने च मन्थरे भविष्यति च कल्याणे किमर्थं परितप्यसे यथा मे भरतो मान्यस्तथा भूयोऽपि राघवः कौशल्यादतिरिक्तं च सोऽनुशुश्रूषते हि माम् राज्यं यदि हि रामस्य भरतस्यापि तत्तदा मन्यते हि यथात्मानं तथा भ्रातृंश्च राघवः कैकेयी वचनं श्रुत्वा मन्थराभिषदुःखिता दीर्घमुष्णं च विनिश्वस्य कैकेयीमिदमब्रवीत्
अर्थदर्शिनि मौर्घ्यानात्मानमवबुध्यसे शोकव्यसनविस्तीर्णे मज्जन्ति दुःखसागरे। राघवो राजा राघवस्यानुयस्सुतः राजवंशात्तु कैकेयी भरतः परिहास्यते। न हि राज्ञः सुताः सर्वे राज्ये तिष्ठन्ति भामिनी स्थाप्यमानेषु सर्वेषु सुमहाननयो भवेत्। तस्माज्ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवा स्थापयन्त्यनवद्याङ्गी गुणवत्स्वितरेष्वपि। असावत्यन्तनिर्भग्नस्तव पुत्रो भविष्यति अनाथवत् सुखेभ्यश्च राजवंशाच्च वत्सले। साहं त्वदर्थे सम्प्राप्ता त्वं तु मानावबुध्यसि। सपत्नीवृद्धौ यामे त्वं प्रदेयं दातुमिच्छसि। ध्रुवं तु भरतं रामः प्राप्य राज्यमकण्टकम् देशान्तरं वा नयिता लोकान्तरमथापि वा। बाल एव हि मातुल्यं भरतो नायितस्त्वया सन्निकर्षाच्च सौहार्दं जायते स्थावरेष्वपि। भरतस्याप्यनुवशः शत्रुघ्नोऽपि समं गतः लक्ष्मणो हि यथा रामं तथा सौभरतं गतः। श्रूयते हि द्रुमः कश्चित् छेत्तव्यो वनजीविभिः सन्निकर्षादिशीकोभिर्मोचितः परमाद्भयात्। गोप्ता हि रामं सौमित्रिर्लक्ष्मणं चापि राघवः अश्विनोरिव सौभ्रात्रं तयोर्लोकेषु विश्रुतम्। तस्मान्न लक्ष्मणे रामः पापं किञ्चित् करिष्यति रामस्तु भरते पापं कुर्यादिति न संशयः। तस्माद् राजगृहादेव वनं गच्छतु ते सुतः। एतद्धि रोचते मह्यं कृशं चापि हितं तव। एवं ते ज्ञातिपक्षस्य श्रेयश्चैव भविष्यति यदि चेत् भरतो धर्मात् पित्र्यं राज्यमवाप्स्यसि। स ते सुखोचितो बालो रामस्य सहजो रिपुः समृद्धार्थस्य नष्टार्थो जीविष्यति कथं वशे। अभिद्रुतमिवारण्ये सिंहेन गजयूथपम् प्रच्छाद्यमानं रामेण भरतं त्रातुमर्हसि। दर्पान्निराकृता पूर्वं त्वया सौभाग्यवत्तया राममाता सपत्नी ते कथं वैरं न शातयेत्। यदा हि रामः पृथिवीमवाप्स्यति प्रभूतरत्नाकरशैलपत्तनां तदा गमिष्यस्य शुभं पराभवं सहैव दीना भरतेन भामिनी। यदा हि रामः पृथिवीमवाप्स्यति ध्रुवं प्रणष्टो भरतो भविष्यति।
हि संचिन्तय राजमात्मजे परस्य चैवाद्य विवासकारणम्।